अथ विष्णुत्रिंशोपचारपूजनं ध्यानम्। सुरकदम्बकैः प्राश्रयेण वै नियतसेवितं गोकुलोत्सवं किरीटकुण्डलं पीतजाम्बरं खलनिषूदनं चिन्तये विभुम्। आवाहनं खगपवाहनं क्षीरजाप्रियं भावभयापहं भुक्तिमुक्तिदं सुरपतिं जगन्नाथमीश्वरं कमलभासमा वाहयाम्यहम्। आसनं विधिमुखामरैर्नम्रमूर्तिभिः प्रणतसंश्रितं दुर्धरादिमत् वरमणिप्रभा भासुरं नवं जानपगृहीयतां स्वर्णमासनं। पाद्यं कुसुमवासितं गन्धविस्तृतं मुनिनिसेवितं सादरेण वै ध्रुवपराशरा भीष्टद प्रभो जनापगृहीयतां पाद्यमोत्तमं कनकसम्पुटे स्थापितं वरं जलसुवर्णमुक्ताफलैर्युतं करसरोरुहाभ्याङ्घृतं मया जनापगृहीयता मर्घ्यमोत्तमम्। आचमनीयं तामरामायुजः सेवना जनाः नृपतिसन्निभाः सम्भवन्ति सुरतरङ्गिणी शोधवारिभिर्जनापगृहीयता माचमं शुभं। पयः स्नानं सुरगावोद्भवं वीर्यवर्धकं निखिलदेहिनां जीवनप्रदं ससधराप्रभं फेनपावकं। संयुतं जनपगृहीयता मर्पितं पयः। दधि स्नानं शुचिपयः समुद्भूतमुत्प्रदं व्रजनिवासिभिः स्वादितं शुभं रजतसन्निभं शीततामयं जनपगृहीयता मर्पितं दधि। घृतस्नानं हुतवः प्रियं क्षीरजोद्भवं सकलदेहिनां सत्त्ववर्धकं कुमुदसदृशं विष्णुदैवतं जनपगृहीयता मर्पितं घृतं। मधुस्नानं माधुलतोद्भवं स्वादुमञ्जुलं माधोपमाक्षिका द्यैर्विनिर्मितं मधुरतामयं गन्धसम्प्रदं माधुहतेर्पितं गृहीयता मधु। शर्करास्नानं मादानकार्मुका द्याविनिर्मिता मधुरतान्विता सर्वपापहा सरसतांगता तारकोपमा जनपगृहीयतां शोधशर्करा। अभ्यङ्गस्नानं कदम्बकेतकी पुष्पसम्भवं मृगमदान्वितं यन्त्रनिर्मितम् अनुपकारिणा भक्तितो मया जनपगृहीयतां तैलमर्पितं। स्नानं हरिपदाम्बुजा नर्मदामही सरयूचन्द्रभागाभ्याहृतं जलजवासितं स्नानहेतवे जनपगृहीयता मर्पितं जलं। वस्त्रं विविधतन्तुभिर्गुम्फितं नवं सूतपनीयभं सोत्तरीयकं। मधुरिपो जगन्नाथ माधव जनपगृह्यतां वस्त्रमर्पितं यज्ञोपवीतं त्रिगुणितं सितैरर्कतन्तुभिः कृतमिदं मया शुद्धचेतसा निगमसम्मतं बन्धमोचकं जनपगृह्यतामुपवीतकं गन्ध मालाय सम्भवं पीतवर्णकं मृगमदादिभिर्वासितं वरं मुदितषट्पदं कुङ्कुमान्वितं जनपगृह्यतां गन्धमर्पितम् अक्षत कमलसंभवा मौक्तिकोपमास्त्रिपथगोदकैः क्षालिताः शिवाः अगरुकुङ्कुमैर्मिश्रितावरा जनपगृह्यतामर्पिताक्षताः पुष्पं तरुणमल्लिका कुन्दमालती बाकुलपङ्कजा नासमुच्चयैः सततसूत्रितं भक्तितो मया जनपगृह्यतां हारमर्पितं श्वेतचूर्णं कदम्बकेतकी वृक्षसंभवं विविधसौख्यदं कान्तिवर्धनं शीतकरोपमं स्नेहसत्कृतं जनपगृह्यतां श्वेतचूर्णकं रक्तचूर्णम् आमरजादिभिर्देववृन्दकैः शिरसि वैधृतं प्राश्रयेण वै तापानसादृशं द्राष्टिमुत्कलं जनपगृह्यतां रक्तचूर्णकं सिन्दूरं गणपतिप्रियं वालसूर्यभं पावनसूनुना स्वीकृतं सदा सुरभिवासितं सूक्ष्मचूर्णकं। जनपगृह्यतां नागसंभवं धूपम् अगरु गोगुला ज्यादिमिश्रितं तपनयोगजोद भूतसौरभम् आमरवृन्दकैः स्नेहसत्कृतं जनपगृह्यतां धूपमोत्तमं दीपम् अनलतैलिनी गोघृतान्वितं तिमिरनाशकं दीप्ततन्तुभिः कनकभाजने स्थापितं मया जनपगृह्यतां दीपमोत्तमं नैवेद्यं पानसदाडिमां त्रादिसत्फलं सुघृतमोदका पूपपायनं रजतभाजने स्थापितं मया जनपगृह्यतां खाद्यमोत्तमम् आचमनीयं जलधिगोद्भवं शीततामयं सकलप्राणिनां प्राणदायकं विधिसमर्पितं शोधचेतसा जनपगृह्यता माचमं शुभं ताम्बूलं खापूरसंभवं पूगचूर्णयुग मृगमदेलुका वासितं वरं फणिलतादलैः क्लीप्तवीणकं जनपगृह्यता मास्यभूषणं दक्षिणाः निखिलयाचिना श्रेष्ठभोगदा निगमसम्मता कर्मपूर्णदा सकलभूजनै वाञ्छिता सदा जनपगृह्यतां हेमदक्षिणा नीराजनं हुतवः प्रियैर्मिश्रितं वरं जलधिजैर्युतं सर्वपापहं मुखविलोकनार्थाय संस्कृतं जनपगृह्यता मार्तिकं शुभं प्रदक्षिणाः वरद सञ्चितं पूर्वजन्मभिर् दहति किल्बिषम् त्वत्प्रदक्षिणाः नरहरिं मुदा शोद्धचेतसा सततमीश्वरं त्वां नमाम्यहम्। नमस्कारः। जय जय प्रभो सात्वतां पते शरणवत्सला भीष्टसाधक यदुपते जगन्नाथ सर्वदा शरणमागतं पाहि पाहि माम। जो इस प्रकार इन मंत्रों के द्वारा भगवान परब्रह्म नारायण विष्णु का पूजन करता है या अपने घर में श्री बालकृष्ण लाल का पूजन करता है, भगवान नारायण शीघ्र ही प्रसन्न हो जाते हैं। आप सभी से निवेदन है, जहां तक यह वीडियो पहुंच रही हो उन सभी से निवेदन है कि इन मंत्रों को श्रवण करने के बाद, याद करने के बाद इनको भगवान नारायण की पूजा में उपयोग करें। साथ ही यदि वीडियो देख रहे हों और हमारे चैनल में नए हैं तो आप सभी से निवेदन है कि चैनल को सब्सक्राइब अवश्य कर लें एवं वीडियो को लाइक करें, कमेंट बॉक्स में अपनी राय अवश्य दें।